तस्याश्चास्यं महद्भीमं वर्तते मम भक्षणे न च मांसा तु बुभुते मम वा निकृतं कृतं तदोहं विपुलं रूपं संक्षिप्य निमिषान्तरा तस्या हृदय माताय प्रपतामि नभस्थलं सा बृहष्टभुज भीमा पपातलवनाम्बसि मया पर्वतसङ्काशा निकृत हृदया सती सुरुणोमि गगतानां च सिद्धानां चारणैः सह राक्षसी सिंहिका भीमा क्षिप्रं हनुमता हता तां हत्वा पुनरेवाहं कृत्यमध्यायिकं स्मरन् गत्वा चाहं महाध्वानं पश्यामि नगमण्डितं दक्षिणं धीरमुदतेर्लङ्का यत्र च पुरी अस्तं दिनकरे यादे रक्षसां निलयं पुरं प्रविष्टोऽहमविज्ञातो रक्षोभिर्भीमविक्रमै तत्प्रविशदश्चाभिकल्पान्त गणसन्निभा अट्टहासं विमुञ्चन्ति नारिकप्युत्थिता पुरः जिगांसन्तीं ददस्तां तु ज्वलदग्निशिरोरुहां सव्यमुष्टिप्रहारेण पारिजित्य सुभैरवां प्रदोषकाले प्रविशं भीतयाहं दयोदितः अहं लङ्कापुरी वीर निर्जिता विक्रमेण ते यस्मात्तास्माद्विजेदाशी सर्वरक्षांशयशेषदः।